हवै मङ्गलम्। ॐ नमो अरिहन्ताणम्। ॐ नमो सिद्धाणम्। ॐ नमो आयर्याणम्। ॐ नमो उवझायाणम्। नमो लोये सवत्साहुणम्। एषो पञ्च नमोकारो। एषो पञ्च नमोकारो। सः पावपणासनो। मङ्गलाणं च सव्येसिं पठमं हवै मङ्गलम्। ॐ नमो अरिहन्ताणम्। ॐ नमो सिद्धाणम्। ॐ नमो आयर्याणम्। ॐ नमो उवझायाणम्। नमो लोये सवत्साहुणम्। एषो पञ्च नमोकारो। एषो पञ्च नमोकारो। सः पावपणासनो। मङ्गलाणं च सव्येसिं पठमं हवै मङ्गलम्। ॐ नमो अरिहन्ताणम्। ॐ नमो सिद्धाणम्। ॐ नमो आयर्याणम्। ॐ नमो उवझायाणम्। नमो लोये सवत्साहुणम्। एषो पञ्च नमोकारो। एषो पञ्च नमोकारो। सः पावपणासनो। मङ्गलाणं च सव्येसिं पठमं हवै मङ्गलम्। ॐ नमो अरिहन्ताणम्। ॐ नमो सिद्धाणम्। ॐ नमो आयर्याणम्। ॐ नमो उवझायाणम्। नमो लोये सवत्साहुणम्। एषो पञ्च नमोकारो। एषो पञ्च नमोकारो। सः पावपणासनो। मङ्गलाणं च सव्येसिं पठमं हवै मङ्गलम्। ॐ नमो अरिहन्ताणम्। ॐ नमो सिद्धाणम्। ॐ नमो आयर्याणम्। ॐ नमो उवझायाणम्। नमो लोये सवत्साहुणम्। एषो पञ्च नमोकारो। एषो पञ्च नमोकारो। सः पावपणासनो। मङ्गलाणं च सव्येसिं पठमं हवै मङ्गलम्। ॐ नमो अरिहन्ताणम्। ॐ नमो सिद्धाणम्। ॐ नमो आयर्याणम्। ॐ नमो उवझायाणम्। नमो लोये सवत्साहुणम्। एषो पञ्च नमोकारो। एषो पञ्च नमोकारो। सः पावपणासनो। मङ्गलाणं च सव्येसिं पठमं हवै मङ्गलम्। ॐ नमो अरिहन्ताणम्। ॐ नमो सिद्धाणम्। ॐ नमो आयर्याणम्। ॐ नमो उवझायाणम्। नमो लोये सवत्साहुणम्। एषो पञ्च नमोकारो। एषो पञ्च नमोकारो। सः पावपणासनो। मङ्गलाणं च सव्येसिं
पठमं हवै मङ्गलम्। ॐ नमो अरिहन्ताणम्, ॐ नमो सिद्धाणम्, ॐ नमो आयर्याणम्, ॐ नमो उवज्झायाणम्, नमो लोये सवत्साहुणम्, एषो पञ्च नमोकारो, एषो पञ्च नमोकारो, सः पावपणासनो, मङ्गलाणं च सव्येसिं, पठमं हवै मङ्गलम्। ॐ नमो अरिहन्ताणम्, ॐ नमो सिद्धाणम्, ॐ नमो आयर्याणम्, ॐ नमो उवज्झायाणम्, नमो लोये सवत्साहुणम्, एषो पञ्च नमोकारो, एषो पञ्च नमोकारो, सः पावपणासनो, मङ्गलाणं च सव्येसिं, पठमं हवै मङ्गलम्। ॐ नमो अरिहन्ताणम्, ॐ नमो सिद्धाणम्, ॐ नमो आयर्याणम्, ॐ नमो उवज्झायाणम्, नमो लोये सवत्साहुणम्, एषो पञ्च नमोकारो, एषो पञ्च नमोकारो, सः पावपणासनो, मङ्गलाणं च सव्येसिं, पठमं हवै मङ्गलम्। ॐ नमो अरिहन्ताणम्, ॐ नमो सिद्धाणम्, ॐ नमो आयर्याणम्, ॐ नमो उवज्झायाणम्, नमो लोये सवत्साहुणम्, एषो पञ्च नमोकारो, एषो पञ्च नमोकारो, सः पावपणासनो, मङ्गलाणं च सव्येसिं, पठमं हवै मङ्गलम्। ॐ नमो अरिहन्ताणम्, ॐ नमो सिद्धाणम्, ॐ नमो आयर्याणम्, ॐ नमो उवज्झायाणम्, नमो लोये सवत्साहुणम्, एषो पञ्च नमोकारो, एषो पञ्च नमोकारो, सः पावपणासनो, मङ्गलाणं च सव्येसिं, पठमं हवै मङ्गलम्। ॐ नमो अरिहन्ताणम्, ॐ नमो सिद्धाणम्, ॐ नमो आयर्याणम्, ॐ नमो उवज्झायाणम्, नमो लोये सवत्साहुणम्, एषो पञ्च नमोकारो, एषो पञ्च नमोकारो, सः पावपणासनो, मङ्गलाणं च सव्येसिं, पठमं हवै मङ्गलम्। ॐ नमो अरिहन्ताणम्, ॐ नमो सिद्धाणम्, ॐ नमो आयर्याणम्, ॐ नमो उवज्झायाणम्, नमो लोये सवत्साहुणम्, एषो पञ्च नमोकारो, एषो पञ्च
सवेसिं पठमं हवै मङ्गलम्। ॐ नमो अरिहन्ताणम्, ॐ नमो सिद्धाणम्, ॐ नमो आयर्याणम्, ॐ नमो उवज्झायाणम्, नमो लोये सवत्साहुणम्, एषो पञ्च नमोकारो, एषो पञ्च नमोकारो, सह पावपणासनो, मङ्गलाणं च सवेसिं पठमं हवै मङ्गलम्। ॐ नमो अरिहन्ताणम्, ॐ नमो सिद्धाणम्, ॐ नमो आयर्याणम्, ॐ नमो उवज्झायाणम्, नमो लोये सवत्साहुणम्, एषो पञ्च नमोकारो, एषो पञ्च नमोकारो, सह पावपणासनो, मङ्गलाणं च सवेसिं पठमं हवै मङ्गलम्। ॐ नमो अरिहन्ताणम्, ॐ नमो सिद्धाणम्, ॐ नमो आयर्याणम्, ॐ नमो उवज्झायाणम्, नमो लोये सवत्साहुणम्, एषो पञ्च नमोकारो, एषो पञ्च नमोकारो, सह पावपणासनो, मङ्गलाणं च सवेसिं पठमं हवै मङ्गलम्। ॐ नमो अरिहन्ताणम्, ॐ नमो सिद्धाणम्, ॐ नमो आयर्याणम्, ॐ नमो उवज्झायाणम्, नमो लोये सवत्साहुणम्, एषो पञ्च नमोकारो, एषो पञ्च नमोकारो, सह पावपणासनो, मङ्गलाणं च सवेसिं पठमं हवै मङ्गलम्। ॐ नमो अरिहन्ताणम्, ॐ नमो सिद्धाणम्, ॐ नमो आयर्याणम्, ॐ नमो उवज्झायाणम्, नमो लोये सवत्साहुणम्, एषो पञ्च नमोकारो, एषो पञ्च नमोकारो, सह पावपणासनो, मङ्गलाणं च सवेसिं पठमं हवै मङ्गलम्। ॐ नमो अरिहन्ताणम्, ॐ नमो सिद्धाणम्, ॐ नमो आयर्याणम्, ॐ नमो उवज्झायाणम्, नमो लोये सवत्साहुणम्, एषो पञ्च नमोकारो, एषो पञ्च नमोकारो, सह पावपणासनो, मङ्गलाणं च सवेसिं पठमं हवै मङ्गलम्। ॐ नमो अरिहन्ताणम्, ॐ नमो सिद्धाणम्, ॐ नमो आयर्याणम्, ॐ नमो उवज्झायाणम्, नमो लोये सवत्साहुणम्, एषो पञ्च नमोकारो, एषो पञ्च
पठमं हवै मङ्गलम्। ॐ नमो अरिहन्ताणम्, ॐ नमो सिद्धाणम्, ॐ नमो आयर्याणम्, ॐ नमो उवज्झायाणम्, नमो लोये सवत्साहुणम्, एषो पञ्च नमोकारो, एषो पञ्च नमोकारो, सव पावपणासनो, मङ्गलाणं च सव्येसिं, पठमं हवै मङ्गलम्। ॐ नमो अरिहन्ताणम्, ॐ नमो सिद्धाणम्, ॐ नमो आयर्याणम्, ॐ नमो उवज्झायाणम्, नमो लोये सवत्साहुणम्, एषो पञ्च नमोकारो, एषो पञ्च नमोकारो, सव पावपणासनो, मङ्गलाणं च सव्येसिं, पठमं हवै मङ्गलम्। ॐ नमो अरिहन्ताणम्, ॐ नमो सिद्धाणम्, ॐ नमो आयर्याणम्, ॐ नमो उवज्झायाणम्, नमो लोये सवत्साहुणम्, एषो पञ्च नमोकारो, एषो पञ्च नमोकारो, सव पावपणासनो, मङ्गलाणं च सव्येसिं, पठमं हवै